नालं वा परमोपकारकम् इदं त्वेकं पशूनां पते पश्यन् कुक्षिगता चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्यपलायनौषधम् अतिज्वालाकरं भीकरं निक्षिप्तं गरलं गले न गिलितं नोद्गीर्णमेव त्वया ज्वालोग्रसकलामरातिभयदः क्ष्वेळः कथं वा त्वया दृष्टं किञ्च करौ धृतः करतले किं पक्वजम्बूफलं जिह्वायां निहितश्च सिद्धघुटिका वा कण्ठदेशे भृतः किन्ते नीलमणिर्विभूषणम् अयं शम्भो महात्मान् वद नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमाप्यालोकनं मादृश तिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेतिः किं प्रार्थनीयं तथा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवति धैर्यं चेदृशम् आत्मानः स्थितिरियं चान्यैः कथं लभ्यते भ्रश्यद्देवगणं त्रसन्मुनिगणं वस्यत्प्रपञ्चं लयं पश्य निर्भय एक एव विहरति आनन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयः प्रचोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यन्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम्